सी तथा सी प्लस प्लस मध्ये रिलेशनल ऑपरेटर इति पाठं प्रति भवद्भ्यः स्वागतम्। अस्मिन् पाठे वयं रिलेशनल ऑपरेटर्स लेस दैन उदाहरणार्थम ए लेस दैन बी, ग्रेटर दैन उदाहरणार्थम ए ग्रेटर दैन बी, लेस दैन आर इक्वल टू उदाहरणार्थम ए लेस दैन आर इक्वल टू बी, ग्रेटर दैन और इक्वल टू उदाहरणार्थम ए ग्रेटर दैन आर इक्वल टू बी, equal to उदाहरणार्थम a equal to b, not equal to उदाहरणार्थम a not equal to b इति विचारान् ज्ञास्यामः। अत्र अहम् Ubuntu operating system 11.10 आवृत्तिः तथा GCC तथा G++ compiler इत्यस्य 4.6.1 आवृत्तिम् उपयुञ्जन् अस्मि। प्रस्तावनया सह आरभामहे। रिलेशनल ऑपरेटर इत्येतम् इंटीजर तथा फ्लोटिंग पॉइंट इत्यस्य संख्यां तोलयितुम् उपयुञ्ज्महे। रिलेशनल ऑपरेटर इत्येतान् उपयोक्तुम् एक्सप्रेशन इत्येतत् यदि अनृतं भवति तर्हि शून्यं तथा यदि ऋतं भवति तर्हि एकम् इति ददाति। इदानीम् अहं रिलेशनल ऑपरेटर इत्येतान् सी प्रोग्राम इत्यस्य साहाय्येन विवृणामि। अहम् इदानीमेव प्रोग्राम् एकं लिखितवान् अस्मि, अतः अहम् एडिटर इत्येतम् उद्घाट्य कोड् इत्येतं विवृणामि। आदौ वेरियेबल् द्वयमपि निश्चिनुमः, ए तथा बि। इदं प्रिंट एफ स्टेटमेंट इत्येतत् यूजर प्रति ए तथा बी इत्यनयोः मौल्यं दातुं सूचयति। इदं स्कैन एफ स्टेटमेंट इत्येतत् ए तथा बी इत्यनयोः मौल्यं स्वीकरोति। इदानीं ग्रेटर देन ऑपरेटर इत्येतम् उपयुञ्ज्महे। इदं ऑपरेटर तस्य उभयपार्श्वस्थ ऑपरेटर इत्येतं तोलयति। ए इत्येतत् बी इत्यस्मात् बृहत् चेत् ऋतम् इति ददाति। इदं प्रिंट एफ स्टेटमेंट इत्येतत् उपरितननियमः ऋतं चेदेव एक्सिक्यूट् भवति। उपरितननियमः यदि अनृतं तर्हि इदं एक्सिक्यूट् न भवति। अनन्तरं कंट्रोल इत्येतत् अग्रिम स्टेटमेंट प्रति गच्छति। इदानीं लेस् देन् ऑपरेटर इत्यस्य विषये ज्ञास्यामः। इदमपि ऑपरेंड इत्येतेषां साम्यं भजति। ए इत्येतत् बी इत्यस्मात् न्यूनं चेत् केवलं इदं ऋतमिति ददाति। इदं प्रिंट एफ स्टेटमेंट इत्येतत् उपरितननियमः यदि ऋतं तर्हि केवलं एक्सिक्यूट् भवति, यदि नास्ति तर्हि एक्सिक्यूट् न भवति। कोड् इत्येतम् एतत्पर्यन्तम् एक्सिक्यूट् कुर्मः। अधो विद्यमानान् प्रथमं कमेंट् कुर्वन्तु। स्लाश् आस्ट्रिक्स् आस्ट्रिक्स् स्लाश् इति टङ्कयन्तु, सेव् नुदन्तु। अहं मम फैल् इत्येतत् रिलेशनल् डाट् सी इति सेव् करोमि। भवतां कीलफलके कण्ट्रोल् आल्ट् तथा टी कीलान् एकदैव नुदन्तु, टर्मिनल् विण्डो इत्येतम् उद्घाटयन्तु। कम्पैल् इति कर्तुं जी सी सी स्पेस् रिलेशनल् डाट् सी स्पेस् माइनस् ओ स्पेस् आर् ई एल् इति टङ्कयन्तु, एण्टर् नुदन्तु। एक्सिक्यूट् कर्तुं डाट् स्लाश् आर् ई एल् इति टङ्कयित्वा एण्टर् नुदन्तु। अहम् ए इत्यस्मै 8, बी इत्यस्मै 3 इति मौल्यं ददामि। 8 इस् ग्रेटर् देन् 3 इति औट्पुट् दर्शयति। भवन्तः इदं कोड् इत्येतम् ए तथा बी इत्यनयोः कृते भिन्नं मौल्यं दत्त्वा एक्सिक्यूट् कर्तुं प्रयतितुं शक्नुवन्ति। कोड् इत्यत्र प्रतिगच्छन्तु, इतः कमेण्ट् इत्येतं डिलिट् कुर्वन्तु तथा अत्र टैप् कुर्वन्तु। इदानीं वयं लेस् देन् आर् ईक्वल् टु आपरेटर् इत्यस्य विषये ज्ञास्यामः। इदम् आपरेटर् तस्य उभयपार्श्वस्थ आपरेटर् इत्येतं तोलयति। ए इत्येतत् बी इत्यस्मात् लघु अथवा समम् इदं ऋतमिति ददाति। इदं प्रिण्ट् एफ् स्टेट्मेण्ट् उपरितननियमः यदि ऋतं तर्हि केवलम् एक्सिक्यूट् भवति। उपरितननियमः यदि अनृतं तर्हि इदम् एक्सिक्यूट् न भवति। अनन्तरम् अग्रिमं स्टेट्मेण्ट् प्रति गच्छति। अग्रिम आपरेटर् ग्रेटर् देन् आर् ईक्वल् टु ए तथा बी इत्येतं तोलयित्वा ए इत्येतत् बी इत्यस्मात् बृहत् अथवा समं चेत् ऋतमिति ददाति। नियमः ऋतं चेत् इदं प्रिण्ट् एफ् स्टेट्मेण्ट् एक्सिक्यूट् भवति। इदानीम् एतत् पर्यन्तं कोड् इत्येतम् एक्सिक्यूट् कुर्मः। सेव् नुदन्तु, टर्मिनल् प्रति प्रतिगच्छन्तु। पूर्ववत् कम्पैल् इत्येतं कृत्वा एक्सिक्यूट् कुर्वन्तु। अहम् ए इत्यस्य 8 तथा बी इत्यस्य 3 इति ददामि। 8 इस् ग्रेटर् देन् आर् ईक्वल् टु 3 इति औट्पुट् दर्शयति। अवशिष्टं कोड् प्रति प्रतिगच्छामः। अत्र तथा इतः मल्टिलैन् कामेण्ट् इत्येतं डिलिट् कुर्वन्तु। इदानीं वयम् ईक्वल् टु आपरेटर् इत्यस्य विषये ज्ञास्यामः। इदं सूचयितुं द्वयम् ईक्वल् सैन् इत्येतं लिखन्ति।
ऑपरेंड द्वयमपि यदि समानं भवति तर्हि इदं ऑपरेटर ऋतमिति ददाति ए तथा बी इति द्वयमपि समानं चेत् इदं प्रिंटर स्टेटमेंट एग्जीक्यूट भवति यदि नास्ति कंट्रोल अग्रिमं स्टेटमेंट प्रति गच्छति एवं नॉट इक्वल टू ऑपरेटर अपि वर्तते ऑपरेटर द्वयमपि यदि न समं तर्हि इदं ऑपरेटर ऋतमिति ददाति ए इत्येतत् बी इत्यस्य कृते यदि समं तर्हि इदं प्रिंटफ स्टेटमेंट एग्जीक्यूट भवति प्रोग्राम इत्यस्य अन्त्यं प्रति गच्छामः रिटर्न 0 इति टङ्कयन्तु सेव नुदन्तु टर्मिनल इत्यत्र प्रति गच्छन्तु पूर्ववत् कंपाइल तथा एग्जीक्यूट कुर्वन्तु ए इत्यस्य 8 बी इत्यस्य 3 इति मौल्यं दद्मः आउटपुट पटलस्य उपरि दृश्यते 8 is not equal to 3. Etavata relational operator ityete katham karyam kurvanti iti drishtavantah. Imam code ityetat anyanya sankhyaya execute kartum prayatatam. Idanim imam program ityetam C++ ityatra lekhanam saralam vartate. Syntax ityatra kechana vaktavyas santi. Aham idanim eva C++ madhye code ityetam likhitavanasmi. Relational operators in C iti program prati code atra vartate. हेडर मध्ये विद्यमानं व्यत्यासं अवलोकयन्तु तथा अत्र यूजिंग स्टेटमेंट इत्येतदपि वर्तते C++ मध्ये सी आउट इत्येतत् आउटपुट स्टेटमेंट वर्तते तथा सी इन इत्येतत् C++ इत्यस्य इनपुट स्टेटमेंट वर्तते अतः एतान व्यत्ययान विहाय कोड द्वयमपि समानमेव सेव नुदन्तु फाइल इत्येतं .cpp एक्सटेंशन इत्यनेन समं सेव कुर्वन्तु अहं मदीयं फाइल इत्येतं relational.cpp इति सेव कृतवान् अस्मि कोड इत्येतं कंपाइल कुर्मः टर्मिनल इत्येतं उद्घाटयित्वा g++ relational.cpp space -o space rel1 इति टङ्कयन्तु एक्जीक्यूट कर्तुं .rel1 इति टङ्कयित्वा एंटर नुदन्तु अहम् ए इत्यस्मै 8 अपि च बी इत्यस्मै 3 इति मौल्यं ददामि आउटपुट दर्शयति आउटपुट सी प्रोग्राम इव दृश्यते इदानीं सामान्य रूपेण अभिमुखीकर्तव्यान् एरर इत्येतान् पश्यामः प्रोग्राम प्रति प्रतिगच्छन्तु अत्र द्वयम् इक्वल साइन इत्यस्य स्थाने एकमेव इक्वल साइन इत्येतं लिखितवन्तः इति चिन्तयन्तु सेव नुदन्तु टर्मिनल प्रति प्रतिगच्छन्तु पूर्ववदेव कंपाइल कुर्वन्तु तथा एग्जीक्यूट अपि कुर्वन्तु अत्र 3 इज इक्वल टू 3 इति दर्शयति अस्माकं प्रोग्राम प्रति प्रतिगच्छामः एतस्य कारणं तु अत्र विद्यमानं तावत् असाइनमेंट ऑपरेटर इत्येतत् अतः बी इत्यस्य मौल्यं ए इत्यस्य कृते दत्तं वर्तते इदानीं इदं एरर इत्येतं समीकुर्मः इतोपि एकं इक्वल साइन इत्येतं टङ्कयन्तु सेव नुदन्तु टर्मिनल प्रति गच्छन्तु पूर्वत कंपाइल कृत्वा एग्जीक्यूट कुर्वन्तु इदानीं आउटपुट समीचीनं वर्तते इदानीं पाठस्यास्य सारांशं ज्ञास्यामः अस्मिन् पाठे वयं रिलेशनल ऑपरेटर्स लेस देन उदाहरणार्थं ए लेस देन बी ग्रेटर देन उदाहरणार्थं ए ग्रेटर देन बी लेस देन आर इक्वल टू उदाहरणार्थं ए लेस देन आर इक्वल टू बी ग्रेटर देन आर इक्वल टू उदाहरणार्थं ए ग्रेटर देन आर इक्वल टू बी इक्वल टू उदाहरणार्थं ए इक्वल टू बी नॉट इक्वल टू उदाहरणार्थं ए नॉट इक्वल टू बी इति विचारान् ज्ञातवन्तः त्रयाणां छात्राणाम् अंकान् इनपुट रूपेण प्राप्य तान् तोलयन्तु कः छात्रः अधिकं प्राप्तवान् इति अन्विषन्तु द्वौ अथवा अधिकजनाः समानमंकं प्राप्तवन्तो वा इति च परिशीलयितुं प्रोग्राम एकम् अभ्यासरूपेण लिखन्तु अधो निर्दिष्ट लिंक मध्ये विद्यमानं चलच्चित्रं पश्यन्तु इदं स्पोकन ट्यूटोरियल इत्यस्य सारांशं वदति भवतां समीपे उत्तमं बैंडविड्थ यदि नास्ति तर्हि इदं अवचिन्वन्तु इमं पाठमाधारीकृत्य स्पोकन ट्यूटोरियल गणः कार्यशालां प्रचालयति ऑनलाइन परीक्षायां ये उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि दीयते अधिकज्ञानार्थं contact@spoken-tutorial.org इति अन्तर्जालद्वारा सम्पर्कं कुर्वन्तु अयं पाठः टाक् टु ए टीचर् इति परियोजनायाः भागः वर्तते इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन् ICT MHRD भारतसर्वकारः इति संस्था समर्थयति अस्य विषये अधिकज्ञानार्थम् अधो विद्यमानं लिंक् पश्यन्तु spoken-tutorial.org/nmeict-intro अस्य पाठस्य प्रवाचकः अनुवादकश्च बेंगलुरुतः शशांकः त्वार् सहयोगाय धन्यवादाः